अथ श्री ब्रह्मचारिणी स्तोत्रम्। दधाना करपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् जपमालाकमण्डलुधराम् ब्रह्मचारिणीं शुभाम्। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभोग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधाना करपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभोग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधाना करपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां।
गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि
तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्।
त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम्
अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां
पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम् नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभोग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम् नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभोग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्
नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु
नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधाना करपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा
वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां
कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनीं त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो ग्रहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी